प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणं सारमवाप्यजन्तो, सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे, ये नाचितं शिवमपि प्रणवन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य, कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां। नित्यं प्रविद्धि धनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैवभुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो, वेणुं ददत्पद्मजास्तां। लोकेन्द्रीकरो रमा भगवती, गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समन्ताः स्थिताः। सेवन्ते तमनु प्रदोषसमये, देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व, विद्याधरां रवराप्सरसाङ्गणश्च। येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने जमाने, सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः, प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणं सारमवाप्यजन्तो, सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे, ये नाचितं शिवमपि प्रणवन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य, कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां। नित्यं प्रविद्धि धनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैवभुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो, वेणुं ददत्पद्मजास्तां।
लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समन्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समन्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो
सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गणश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्
गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधराम्रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समन्ताः स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधराम्रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते
जन्म जन्मषु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजाम् नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणवन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजाम् नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गळश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः
अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समन्ताः स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधराम्रवराप्सरसाङ्गणश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां
नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गणश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घ्रिसरोजपूजां नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके कैलासशैवभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी घृतवल्लकी सत्मखो वेणुं ददत्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गणश्च येऽन्ये त्रिलोकनिकलयः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः
एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। इति श्रीस्कन्धपुराणान्तर्गत प्रदोषस्तोत्राष्टकं सम्पूर्णम्।